ननेन निमिकेण जुषुणा जुत्कारेण दुष्यवनेन दुषुणा तदिन्द्रेण जयत तत्सद्वञ्जुधो नर इको हस्तेन पृषाद इको हस्तैः तनिगङ्गिभिर्पसि सकुदृष्टा सयुध इन्द्रो गणेन तग्गो दुष्टजित्सोमपाबाहुदृतिग्रादन्नवा प्रतिहिताभिरस्त प्रियश्वते परिदीय रथेन रक्षोहामितरा अपबाधमानः प्रभञ्जन्सेनाः प्रमीळो जुधाजयन् स्वागमेद्यापिता रथानां बलविन्यासवीरः प्रवीरः तास्वान्वाजी समान उग्रः अविवीरो अभिरुतवा सहोजा जैत्रमिन्द्ररथ मादिष्ट गोपिता गोत्रभिदं मुद्रबाहुञ्जयन्तमजम प्रमीणन्तमोजस इव गोतजात अनुवीरयतवामिन्द्रगोतकायो अनुषगोरपद्वम् अविगोत्राणि सहसा गाहमानोदयोभिरः ततमन्युरिन्द्रः दुष्यवनः प्रीतनाखाडयुध्यो अस्माकगोसेना अवतु प्रयुषो इन्द्र आसान्नेदा बृहद्वत् दक्षिणादुन्यः पुर एतुषो महादेवसेना नाम्बिभञ्जतीनां जयन्तीनां मरुतो जन्तकरम् इन्द्रश्यापृषपारुडस्य राज्ञा आदित्यानां मरुताग्गो सरद उग्रं महामनसां भुवनस्यवानां गोको देवानां जयता मुदस्तात्ता